नमस्सर्वेभ्यः। वयम् इदानीं रमाकुमार इति अद्भुतपदस्य स्वरूपम् उद्दिश्य किञ्चित् विचारयामः। प्रायशः सर्वासु भाषासु सहस्रशः लक्षशः पदानि विद्यन्ते। तेषु पदेषु कानिचन पदानि आद्यक्षरतः अंत्याक्षरपर्यन्तम् अंत्याक्षरतः आद्यक्षरपर्यन्तम् एकरूपेण उच्चार्यन्ते। तादृशानि पदानि वयम् अनुलोमविलोमपदानि इति वदामः। एकम् उदाहरणं स्वीकुर्मः। नयन आद्यक्षरतः अंत्याक्षरपर्यन्तम् अंत्याक्षरतः आद्यक्षरपर्यन्तम् एकरूपेण प्रवर्तते। विकटकवि इति पदं विचारयामः। आद्यक्षरतः अंत्याक्षरपर्यन्तम् अंत्याक्षरतः आद्यक्षरपर्यन्तम् एकरूपेण एव उच्चार्यते। आङ्ग्लभाषायाम् एतानि पदानि पैलिण्ड्रोम्स् इति व्यवह्रियन्ते। वयं कानिचन उदाहरणानि दर्शयामः। मैडम ऐ एम् आडम उभयपार्श्वतः एकरूपेण उच्चार्यते। एबल वाज ऐ ऐ सा एल्बा इदं वाक्यं नेपोलियन् महोदयस्य वाक्यम्। एतदपि पैलिण्ड्रोम् इत्यस्य अन्यम् उदाहरणम्। वयम् अपरम् उदाहरणं पश्यामः। वाज इट् ए कार् आर् ए कैट् ऐ सा। एतत् उभयपार्श्वतः एकरूपेण उच्चार्यते। एतादृशानि पदानि बहु विद्यन्ते भाषासु। संस्कृतभाषायाम् एतादृशम् अनुलोमविलोमम् उपयुज्य बहूनि काव्यानि रचितानि। रामकृष्ण अनुलोम विलोम काव्यं, यादव राघवीयम् इत्यादीनि काव्यानि आद्यक्षरतः अंत्याक्षरपर्यन्तम् अंत्याक्षरतः आद्यक्षरपर्यन्तम् एकेनैव रूपेण प्रवर्तन्ते। आद्यक्षरतः अंत्याक्षरपर्यन्तं वयं पठामश्चेत् रामायणम् आगच्छति। अंत्याक्षरतः आद्यक्षरपर्यन्तं वयं पठामश्चेत् कृष्णचरितम् आगच्छति। इदानीम् एकम् असदृशम् अनुलोमपदम् अनुलोमविलोमपदम् उद्दिश्य वयं किञ्चित् विचारयामः। संस्कृतभाषायाम् एकं पदमस्ति। तच्च पदं रमाकुमार इति। इदं पदं न केवलम् अनुलोमविलोमरूपं, परन्तु तत्पदं सर्वरूपेण मन्मथः इति अर्थं प्रदर्शयति। वयम् इदानीम् एतत् पदमुद्दिश्य किञ्चित् विचारयामः।
आन्ध्रसाहित्ये वसुचरित्रमिति एकं काव्यमस्ति। तच्च काव्यं भट्टमूर्तिमहोदयः विरचितवान्। तस्य काव्यस्य नायकः वसुराजः, नायिका गिरिका। सा वसुराजं इच्छति, परिणतिमिच्छति। तस्याः वसुराज्ञी अनुरागः अस्ति। वसुराजी अनुरागः अवर्धत। सा विरहावस्थायाम् अस्ति। तस्याः सख्यः ताम् एकम् अरण्यं नीतवत्यः। सा अरण्ये सञ्चरन्ती यत्र यत्र पश्यति तत्र तत्र मन्मथमेव पश्यति। सा यत्र यत्र पश्यति तस्याः मन्मथः एव दृष्टिगोचरः भवति। अमुं सन्दर्भम् आधारीकृत्य एकं पद्यं विरचितवान्। అరమి రమాకుమారుడు అప్పుడు అగ్రతలంబున వచ్చి నిలిచి ఇది పద్యం విరచితవాన్। తత్ర మన్మథः इत्यर्थे रमाकुमार इति पदम् उपयुक्तवान्। मन्मथः इत्यस्य संस्कृतभाषायां बहूनि पदानि सन्ति, परन्तु कविः उद्देश्यपूर्वकं रमाकुमार इति पदम् उपयुक्तवान्। इदानीं रमाकुमार इति पदस्य स्वरूपं विचारयामः। रमाकुमार इति वयं व्यस्तरूपेण पठामश्चेत् रमाकुमार आगच्छति। रमाकुमार रमाकुमार इति वयं रमाकुमार इति पदस्य अर्थं विचारयामश्चेत् रमायाः कुमारः रमाकुमारः मन्मथः इति वयं रा इति प्रथमाक्षरं निष्कास्य पठामश्चेत् मा कुमारः, मायाः कुमारः मा कुमारः। मा नाम लक्ष्मी, लक्ष्म्याः कुमारः मन्मथः। इति वयं मा इति अक्षरमपि निष्कास्य पठामश्चेत् कुमारः आगच्छति। कुमारो नाम मन्मथः। कुमारो मन्मथो मारः प्रद्युम्नो मेनकेतनः इत्यमरः। इति वयं कु इति अक्षरमपि निष्कास्य पठामश्चेत् मारः आगच्छति। मारः नाम मन्मथः। मदनो मन्मथो मारः। इति वयं मा इति अक्षरमपि निष्कास्य पठामश्चेत् रा आगच्छति। रा इत्यस्य अर्थः मन्मथः। रस्य आजीवः राजीवः। मन्मथस्य जीवनाधारः पद्मं। पद्मं तावत् मन्मथस्य आधारभूतं भवति। अरविन्दम् अशोकञ्च सूतञ्च नवमल्लिका नीलोत्पलञ्च पञ्चैते पञ्चबाणस्य सायकाः। मन्मथस्य बाणरूपेण उपयोगार्हतां भजते। रमाकुमारः इत्यस्य मन्मथः इत्यर्थः, माकुमारः इत्यस्य मन्मथः इत्यर्थः, कुमारः इत्यस्य मन्मथः इत्यर्थः, मारा इत्यस्य मन्मथः इत्यर्थः, रा इत्यस्यापि मन्मथः इत्यर्थः। इति वयं रमाकुमारः अन्ततः पश्यामश्चेत् रमाकुमारः एव आगच्छति। तथा च एतादृशं पदं
कस्यामपि भाषायां न विद्यते इति मम विश्वासः। एतादृशं पदम् उपयुज्य काव्यं कुर्वतः भट्टमूर्तिमहोदयस्य प्रतिभा अद्वितीया असदृशा च परिवर्ति इति मम विश्वासः। नमस्कारः।